नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुप्रचोदयात् दशकम् इव नववर्षु सप्तद्वीपादि मध्योद्भवे भुव वर्षे। गौरी गौरीप्रधानवनिता जनमात्रभाजी शर्वेन मन्द्रनुदिभिः समुपास्यमानं सङ्घर्षणात्मकमधीश्वर संश्रये त्वां भद्राश्वनामक इलावृतपूर्ववर्षे भद्रस्रवोऽभि ऋषिभिः कल्पान्दगूढनिगमो धरणप्रवीणं ध्यायामि देव हयशीर्षतनुं भवन्दम् ध्यायामि दक्षिणगते हरिवर्षवर्षे प्रह्लादमुख्यपुरुषै परिषेव्यमाणम् उत्तुङ्गशान्तधवलाकृतिमेकशुद्धज्ञानप्रदम् नरहरिं भगवन् भवन्दम् वर्षे प्रतीचि ललिदात्मनिकेतुमाले लीलाविशेषलसितस्मितशोभनाङ्गं लक्ष्म्या प्रजापदि सुधैश्च निषेव्यमाणं तस्याप्रियाय धृतकामतनुं भजे त्वां रम्ये ह्युदीचि खलु रम्यकनाम्नि वर्षे तद्वर्षनाथमनुवर्य सपद्यमाणं भक्तैकवत्सलममत्सरहृत्सुभान्दं मत्स्याकृतिं भुवननाथ भजे भवन्दं वर्षं हिरण्मयसमाह्वयमौत्तराहमासीनमद्रिधृदि कर्मढकामढाङ्गम् संसेवते पितृगणप्रवरोर्यमायं तं त्वां भजामि भगवन्परचिन्मयात्मन् कुरुषु प्रियया धरण्या संसेवितो महितमन्द्रनुदि प्रभेदै त्वं पाहि विज्ञनुद यज्ञवराहमूर्ते यां यां दिशं भजति किं पुरुषाख्यवर्षे संसेवितो हनुमता दृढभक्तिभाजा सीताभिरामपरमाद्भुतरूपशाली रामात्मकपरिलसन् परिपाहि विष्णो श्रीनारदेन सह भारतखण्डमुख्यैस्त्वं सांख्ययोगनुदिभिः समुपास्यमानः आकल्पकालमिह साधुजनाभिरक्षी नारायणो नरसख परिपाहि भूमन् प्लाक्षेर्करूपमयिशाल्मलिन्दुरूपं द्वीपे भजन्ति कुशनामनि क्रौञ्जेऽम्बुरूपमथ वायुमयं च शाके त्वां ब्रह्मरूपमपि पुष्करनां निलोका सर्वैर्धुवादिभिरुडुप्रकरैर्ग्रहैश्च पुच्छादिकेष्वयवेष्वभिकल्प्यमानैः त्वं शिंशुमारवपुषा महतामुपास्य सन्ध्यासुरुन्धिनरकं मम सिन्धुशायिन् पादालमूलभुवि शेषतनुं भवन्दं लोलैककुण्डलविराजिसहस्रशीर्षं नीलाम्बरं धृतहलं भुजगाङ्गनाभिर्जुष्टं भजे हरगदान् गुरुगेहनाथ